विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च
शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा
विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा
विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा
विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा
विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा
विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा विद्याप्रदां विजयदां जयदां च शत्रुनिवारिणीं सर्वभयापहां ध्यानस्थितां ध्यानफलप्रदां च नमामि देवीं बगिलामुखीं सदा